भगवत्पादपादाब्जपांसवः सन्तु सन्ततम् अपारासार संसार सागरोत्तारसेतवः। नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम् उद्धृता वेदसागरात्। स्तुवन्मोहतमस्तोम भानुभावमुपेयुषः स्तुमस्तान् भगवत्पादान् भवरोगभिषग्वरान्। नमामि शङ्कराचार्य गुरुपादसरोरुहं यस्य प्रसादान् मूढोऽपि सर्वज्ञोऽहं सदास्म्यहम्। तं वन्दे शङ्कराचार्यं लोकत्रयशङ्करम् सतर्कनखरोद्गीर्णवावधूकमतङ्गजम् आनन्दघनम् अद्वन्द्वं निर्विकारं निरञ्जनं भजेऽहं भगवत्पादं भजतामभयप्रदम्। यानुभूतिः स्वयं ज्योतिरादित्येशानविग्रह शङ्कराख्या च तं नौमि सुरेश्वरपदास्पदम्। विचार्यं सर्ववेदान्तैः सञ्चार्यं हृदयाम्बुजे प्रचार्यं सर्वलोकेषु आचार्यं शङ्करं भजे। हरलीलावताराय शङ्कराय वरौजसे कैवल्यकलना कल्पतरवे गुरवे नमः। यमाश्रिता गिरां देवी नन्दयत्यात्मसंश्रितान् तमाश्रये श्रियाजुष्टं शङ्करं करुणानिधिम्। नमः श्रीशङ्कराचार्य गुरवे शङ्करात्मने शरीरिणां शङ्कराय शङ्करज्ञानहेतवे। विष्णवे व्यासरूपाय ब्रह्मसूत्रकृते नमः। महेशाय च तद्भाष्यकृते शङ्कररूपिणे संसाराब्धिनिषण्णाग्न्यनिकरप्रोज्जिहीर्षया कृतसंहननं वन्दे शङ्करं लोकशङ्करम्। श्रीगुरुं भगवत्पादं शरण्यं भक्तवत्सलं शिवं शिवकरं शुद्धम् अप्रमेयं नमाम्यहम्। वेदान्तार्थाभिधानेन सर्वानुग्रहकारिणं यतिरूपधरं वन्दे शङ्करं लोकशङ्करम्। सर्वतन्त्रस्वतन्त्राय सदात्माद्वैतरूपिणे श्रीमते शङ्करार्याय वेदान्तगुरवे नमः। वेदान्तार्थतदाभासनीरक्षीरविवेकिनं नमामि भगवत्पादं परहंसधुरन्धरम्। अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमवादयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। अखिलपरमहंसदेशिकम् आगमगूढार्थदर्शकं प्राज्ञं स्वानन्दपूर्णसागरम् अनिशमहं नौमि शङ्कराचार्यम्। वक्तारमासाद्य यमेव नित्या सरस्वती स्वार्थसमन्वितासीत्। निरस्तदुस्तर्ककलङ्कपङ्का नमामि तं शङ्करमर्चिताङ्घ्रिम्। यद्वैदिका बोधयितुं सहस्रं शब्दाः प्रवृत्ता इति नेति नेति
तच्छङ्करानन्दसरस्वतीति ख्यातं परं दैवतमाश्रयामः। नमाम्यभोगिपरिवारसम्पदं निरस्तभूतिमनुमार्धविग्रहम् अनुग्रमुन्मृदितकाललाञ्छनं विना विनायकम् अपूर्वशङ्करम्। यदीयवाक्सूर्यरुचिप्रणाशितो हृदन्धकारो नमतामशेषतः महात्मनः शिष्यहिते सदा रतान् नमामि तान् शङ्करपूज्यदेशिकान्। प्रचण्डपाखण्डविखण्डनोद्यतं त्रयीशिरोऽर्थप्रतिपादने रतं बुधैर्नुतं योगकलाभिरावृतं नमामि तं शङ्करदेशिकं ततम्। विमथ्यवेदोदधितः समुद्धृतं सुरैर्महाब्धेस्तु यथा महात्मभिः तथामृतं ज्ञानमिदं हि यैः पुरा नमो गुरुभ्यः परमीक्षितं च यैः। विदिताखिलशास्त्रसुधाजलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भव शङ्करदेशिक मे शरणम्। महामोहपङ्के विरिञ्चाचरान्तं प्रजाहस्तिनं मग्नमालोक्य भाष्यैः जलैः क्षालयित्वात्मविद्यादिवं यो नयत्येकलं शङ्करं तं नमामि। उद्धृत्य वेदपयसः कमलामिवाब्धेः आलिङ्गिताखिलजगत्प्रभवैकमूर्तिं विद्यामशेषजगतां सुखदाम् अदाद्यः तं शङ्करं विमलभाष्यकृतं नमामि। मीमांसया कपटतो भुजगाम्बयेव स्वाधीनताम् उपनिषद्विनतेव नीता येनोद्धृतामृतफलेन गरुत्मतेव तस्मै नमो भगवते अद्भुतशङ्कराय। यद्भाष्यसागरजयुक्तिमणीन् प्रकीर्णान् प्राप्याधुना कतिपयान् कवयो भवन्ति तस्मै नमो जनमनोब्जदिवाकराय कृत्स्नागमार्थनिलयाय यतीश्वराय। संसारसर्पपरिदष्टविनष्टजन्तुसञ्जीवनाय परया कृपयोपपन्नः ब्रह्मावबोधपरमौषधमुद्वहन्यः तं शङ्करं परतरं भिषजां भजामि। काले शिवः क्रमवशात् कलिदोषदुष्टे यः सम्प्रदायरहितं तदपेक्ष भूयः क्षोण्यामवातरदशेषजगद्हितार्थी श्रीशङ्कराख्यममलं गुरुमाश्रयेतम्। त्रिवर्गेणाक्रान्ते जननमरणादिव्रणभुवा जनेऽस्मिन् सर्वस्मिन् स्थिमिरपरिणाहैकशरणे निषेक्तुं निध्यातोऽमृतमगपतिः शङ्कर इति स्वनामव्याख्यातुं जयति कुहनाभिक्षुरनिशम्। यद्भाष्योक्तेर्लवपरिजुषश्छात्रवर्गा महान्तो निर्भिन्दन्ति प्रबलमतयो वादिशैलं समस्तम् यैर्वेदाब्धेरमृतमिव सद्भाष्यमात्मप्रकाशम् तत्पादाब्जं स्फुरतु हृदये ह्युद्धृतं सर्वदा मे। यत्पादाब्जप्रभव विमल श्रीपरागालिभास्वान् मत्स्वान्तस्थं प्रणुदति तमः पुञ्जमत्यन्तचण्डम् यत्कारुण्यप्रवाहं
विप्लव परिजुषा तारितोनेन तूर्णम् संसाराब्धिः प्रणतिरनिशं स्यात् गुरूणां पदाब्जे अधिगतभिदा पूर्वाचार्यानुपेत्य सहस्रधा सरिदिव महीभागान् सम्प्राप्य शौरिपदोद्गता जयति भगवत्पाद श्रीमन्मुखाम्बुज निर्गता जननहरिणी सूक्तिर्ब्रह्माद्वयैकपरायणा आशैलादुदयात्तथास्तगिरितो भास्वद्यशो रश्मिभिः व्याप्तं विश्वमनन्धकारमभवद्यस्य स्म शिष्यैरिदम् आराज्ञानगभस्तिभिः प्रतिहतश्चन्द्रायते भास्करः तस्मै शङ्करभानवे तनुमनो वाग्भिर्नमस्यात् सदा यद्भाष्याम्बुजजात मधुरप्रेयो मधुप्रार्थना सार्थव्यग्रधियः समग्रमरुतः स्वर्गेऽपि निर्वेदिनः यस्मिन् मुक्तिपथः पथेन मुनिभिः सम्प्रार्थितः सम्बभो तस्मै भाष्यकृते नमोऽस्तु भगवत्पादाभिधां बिभ्रते मिथ्याज्ञान विजृम्भमान जगताम् अभ्यन्तरे भुञ्जतः स्वारब्धानि निरीक्ष्य जीवनिचयान् मूढान् अविद्यावशान् देवः कारुणिकोऽवतीर्य समशासद्यस्तु शारीरके भाष्यं तं प्रणमामि शङ्कर गुरुं निःश्रेयसावाप्तये यो लोकोपकृतिप्रविष्टहृदयो जित्वाति बाह्यं मतम् श्रीमच्छङ्कर शब्दपूर्वभगवत्पादाभिधानं गतम् सद्वेदान्तरहस्यवत् स्फुटितवान् गोप्यं रहो मानवम् तं वन्दे भगवन्तम् अन्तकरिपुं सर्वान्तरायच्छिदम् सूत्रप्रग्रहवेदवाजिनि महन्मीमांसकस्यन्दने तिष्ठन् भाष्यपिनाकम् उज्ज्वलगुणं कृत्वात्मधीसायकम् आकृष्य प्रदहन्न शेषविपदा मूलं पुराणां त्रयम् भूयान्नोऽभिनवः पुरारिरशुभस्योच्छित्तये शङ्करः संसाराध्वनितापभानुकिरणप्रोद्भूतदाहव्यथाखिन्नानां जलकाङ्क्षया मरुभुवि भ्रान्त्या परिभ्राम्यताम् अत्यासन्न सुखाम्बुधिं सुखकरं ब्रह्माद्वयं दर्शयन्त्येषा शङ्कर भारती विजयते निर्वाणसन्दायिनी वेदान्तोदरवर्ति भास्वदमलं ध्वान्तच्छिदस्मद्धियो दिव्यं ज्ञानम् अतीन्द्रियेऽपि विषये व्याहन्यते न क्वचित् यो नो न्यायशलाकयैव निखिलं संसारबीजं तमः प्रोत्सार्याविरकार्षीत् गुरुः पूज्याय तस्मै नमः येनाद्वन्द्वमखण्डमक्षयपदं प्रादर्शितापापहं भाष्यग्रन्थिनिबन्धनैः श्रुतिशिरोवाक्यार्थविद्योतिभिः नित्यो यत्र समस्तसद्गुणगणस्तं शङ्कराचार्यगीः विख्यातं मुनिमौलिलालितपदद्वन्द्वं सदा संश्रये श्रीसम्बन्धमुदीक्ष्य वाचकपदे यान् शार्ङ्गिणं वैष्णवाः चन्द्रोत्तंसपदास्पदत्वकलनात् शम्भुं च शैवा विदुः आनन्दाद्वयशोभमानपरमप्रेमास्पदं योगिनः तान् पादाम्बुजरेणुधूततमसो वन्दे सदा श्रीगुरून् वेदान्तार्थविभासकाय गुरवे शान्तिरूपाय
शान्ताय सन्न्यासिने नानावादिनगेन्द्रसङ्घपवये योगीन्द्रवन्द्याय च मोहध्वान्तदिवाकराय भगवत्पादाभिधां बिभ्रते तस्मै भाष्यकृते नमोऽस्तु सततं पूर्णाय बोधात्मने वेदाद्यागमदुग्धसिन्धुमथनात् तन्मेयमन्थाद्रिणा दिव्या भोगविचारवासुकिवशादाश्रित्य धैर्यं परम् ब्रह्मोद्बोधसुधां विधाय दयया मर्त्यानमर्त्यानमी कुर्वन्तो गुरवो जयन्ति जगतां लक्ष्मीशवद्रक्षकाः यद्वक्त्राम्बुजनिःसृतं परमकं श्रीसूत्रभाष्यामृतं पीत्वा मादृशजीवभङ्गनिचयानन्दन्ति मोक्षाङ्गणे नानावादिमदे भभञ्जनमहाव्यग्रोग्रकण्ठीरवान् वन्दे व्यासमुनीन्द्रशङ्करमुखान् सद्देशिकान्स्तानहम् ये वेदान्तसुधोदधिं सुमनसां निःश्रेयसाय स्वयं निर्मथ्योदहरन्निरूपणगुणावृत्तेन चेतो मथा अद्वैतामृतमासुरान् उशैनामास्वादनीयेतरत् तानास्माकगुरोरुपैमि भगवत्पादादिमान् देशिकान् योऽयं दैवत सार्वभौमविभवो विश्वाधिको रुद्र इत्याद्यैर्ह्याद्यवचोभिरद्वयपरैरद्यापि संस्तूयते अद्वैतात्मविबोधनाय विदुषामिच्छासमङ्गीकृतत् श्रीमच्छङ्करदेशिकेन्द्रवपुषं श्रीशङ्करं भावये क्वे मे शङ्कर सद्गुरोर्गुणगणादिज्जालकूलङ्कषाः कालोन्मीलितमालती परिमलावष्टम्भमुष्टिन्धयाः क्वाहं हन्त तथापि सद्गुरुकृपा पीयूषपारम्परी मग्नोन्मग्न कटाक्षवीक्षणबलादस्मि प्रशस्तोऽर्हताम् श्रीमच्छङ्कर सद्गुरोर्भगवतो गाधाम साधारणीम् वाणीनः प्रतनीयसीं मुहुरिमां गाढुं समुत्कण्ठते तन्मूर्तिः प्रभुरेव भक्तजनता वात्सल्यवैपुल्यभूः अस्यै साधु ददातु शस्तदयया हस्तावलम्बं हरः देशे कालटिनाम्नि केरलधरा शोभाकरे सद्विजे जातश्रीपतिमन्दिरस्य सविधे सर्वज्ञतां प्राप्तवान् भूत्वा षोडशवत्सरे यतिवरो गत्वा बदर्याश्रमम् कर्ता भाष्यनिबन्धनस्य सुकविः श्रीशङ्करः पावनः पाराशर्यवचो विलासमसृणैः सूत्रैः क्रमेणाततैः अत्यस्तैः प्रकटीचकार भगवान् यो भाष्यसंज्ञं पटम् अज्ञानोद्भवजाड्यनाशकरणं स्वानन्ददं सेविनाम् तं वन्देऽखिलयोगिवन्द्यचरणं श्रीशङ्करं शङ्करम् अद्वैतार्णवपूर्णचन्द्रमभिधा पद्माटवीभास्करम् विद्वत्कोटिसमर्चिताङ्घ्रियुगलं प्रद्वेषिकक्षानलम् हृद्याभेद्य समस्तवेदजनितप्रोद्यद्विवेकाङ्कुरम् स्विद्यद्वागमृतं परात्परगुरुं श्रीशङ्करं तं भजे येषां धीसूर्यदीप्त्या
प्रतिहति मगमन्नाशमेकान्ततो मे ध्वान्तं स्वान्तस्य हेतोर्जननमरणसन्तानदोलाधिरूढेः येषां पादौ प्रपन्ना श्रुतिशमविनयैर्भूषिता शिष्यसङ्घाः सद्यो मुक्ताः स्थितास्तान् यतिवरमहितान् यावदायुर्नमामि वेदान्ताम्भोगभीरा नयमकरकुला ब्रह्मविद्याब्जषण्डा पाषण्डोत्तुङ्गवृक्षप्रमथननिपुणा मानवीचितरङ्गा यस्यास्योत्था सरस्वत्यखिलभवभयध्वंसिनी शङ्करस्य गङ्गा शम्भोः कपर्दादिव निखिलगुरोर्नौमि तत्पादपद्मम् मेधायाथात्म्यसिद्ध्यै भवतु भगवती दग्धजीवच्छरीरं म्लेच्छाला पाहि मूर्च्छा निमिषदुपनिषज्जीवजीवातुरुक्तिः अद्वैतब्रह्मराद्धान्तिकसकलपुराणेतिहासोपक्लृप्ताम् आप्ता साम्राज्यपीठे मनघजनमनः शङ्करी शाङ्करीनः दृष्ट्वा यो दिव्यदृष्टिः कलियुगसमये मन्दभाग्या मनुष्याः तस्मात् तन्त्रप्रपञ्चः सुरयजनविधिर्मत्कृतो निष्फलः स्यात् इत्याविर्भूय पृथ्व्यां पुनरपि कृतवान् तन्त्रसारं गिरीशः तं वन्दे शङ्कराख्यं महिततममनः प्रार्थनीयार्थरूपम् वेदान्तार्थं गभीरं ह्यतिसुगमतया बोधयामीति विष्णुः व्यासात्मा सूत्रयत्तद्दुरधिगममभूद्वादिदुर्बुद्धिभेदात् भिन्दन् दुर्बुद्धिभेदं य इह करुणया भाष्ययद्भाष्यमेतत् तं वन्दे सर्ववन्द्यं त्रिजगति भगवत्पादसंज्ञं महेशम् वेदान्तव्रातनीरं शतपथकथितन्यायरत्नप्रपूरं पारावारं सुतारं निगममुखषडङ्गात्मसद्ग्राहघोरं कारं कारं सुगाहं श्रुतमतमथितैर्ब्रह्मविद्यामृतं यः प्रादादाय तस्मादशरणशरणं शङ्करं तं नमामः श्रीगौरीनाथ तत्त्वं सकलमुनिकृतं वेदवेदान्तवेद्यं साक्षात् कैवल्यरूपं विधिहरिणमितं भोगमोक्षप्रदं च सत्यज्ञानादिरूपं प्रकटितमकरोत् ब्रह्मनिर्वाणमेकं वन्देऽहं सेवकानामखिलसुखकरं शङ्कराचार्यमूर्तिम् वन्देऽहं सेवकानामखिलसुखकरं शङ्कराचार्यमूर्तिम्